ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रोत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयते तराम्। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र लिङ्गानुशासनम् इत्याख्यं प्रकरणं पठन्तः स्मः। लिङ्गानुशासनम् इत्याख्यस्य प्रकरणस्य अस्मत्क्रमे षष्ठः पाठः गतपाठः प्रवृत्तः। तत्रापि पुल्लिङ्गाधिकारः इति अवान्तरप्रकरणं पठ्यमानं वर्तते। अस्य च चतुर्थः पाठः गतपाठः प्रवृत्तः। अत्र अस्माभिः आदौ तावत् सूत्रं पठितं रोपधः। रोपधः शब्दाः पुंसि भवन्ति। क्षुरः अङ्कुरः इति उदाहरणद्वयं दृष्टं। ततः केदारोदरादस्र शरीरकन्दरमन्दारपञ्जराजरजठराजिर वैरचामरपुष्करगह्वर कुहरकुटीरकुटीरचत्वरकाश्मीर नीर अंबर शिशिर तंत्र यंत्र नक्षत्र क्षेत्र मित्र कलत्र चित्र मूत्र सूत्र वक्त्र नेत्रगोत्र अंगुलित्र फलत्र शस्त्र शास्त्र वस्त्रपत्र पात्र छत्राणि नपुंसके इति सूत्रं पठितम्। एते शब्दाः रोपधः सन्तः अपि तत्र नपुंसकलिङ्गे भवन्ति इति अपवादत्वेन एषा व्यवस्था दृष्टा। ततः शुक्रमदेवतायां शुक्र इति शब्दः यः वर्तते सः नपुंसकलिङ्गे भवति, अदेवतायां वाच्ये इत्युक्तम्। अतः शुक्रं रेतः, रेतः रेतसि रेतांसि, अन्यथा शुक्रः इति यदा देवतावाचकः अयं शब्दः भवति तदा तु पुल्लिङ्गता एव भवति इति। तदनन्तरं अग्रिमं सूत्रं पठितं। चक्रवज्रान्धकारसारावारपार क्षीरतोमरशृङ्गारभृङ्गारमन्दारोशीरतिमिरशिशिराणि नपुंसके च। एते शब्दाः पुल्लिङ्गे अपि भवन्ति नपुंसकलिङ्गे अपि भवन्ति। चक्रः चक्रमित्यादीनि उदाहरणानि अत्र दृष्टानि। ततः शोपधः इति सूत्रं पठितं। शोपधाः तत्र पुल्लिङ्गे भवन्ति। वृक्षः वृषः वृक्षः इति रूपद्वयं पठितम्। अत्रापि अपवादः दृष्टः। तत्र शिरीष शीर्षाम्बरीष पीयूष पुरीष किल्बिष कल्माषाणि नपुंसके इति। शिरीषम् इमानि शोपधः सन्ति अपि नपुंसकलिङ्गे भवन्ति पदानि। ततः यूषकरीष मिष विषवर्षाणि नपुंसके च। यूष इत्यादयः एते शब्दाः पुल्लिङ्गे अपि भवन्ति नपुंसकलिङ्गे अपि भवन्ति इति पठितम्। तदनन्तरं सोपधः इति सूत्रं पठितं। सोपधः शब्दाः पुल्लिङ्गे भवन्ति। वत्सः वायसः महानसः इति उदाहरणानि दृष्टानि। अत्र अपवादः दृष्टः। पनस बिसबुस साहसानि नपुंसके इति। ततः तत्र सोपधाः अन्येपि शब्दाः दृष्टाः अग्रिमसूत्रमाध्यमेन, ये पुल्लिङ्गे अपि भवन्ति नपुंसकलिङ्गे अपि भवन्ति। तत्र चमसांस रस निर्यास उपवास कार्पास वासभास कासकांस मांसानि नपुंसके च इति सूत्रेण अत्र व्यवस्था दृष्टा। ततः कंसञ्च प्राणिनि इति सूत्रं पठितं। तत्र प्राणिवाचकात् भिन्ने अर्थे कंसशब्दः लिङ्गद्वये अपि भवति। प्राणिवाचकश्चेत् तदा तु पुल्लिङ्गे एव भवति। कंसो नाम कश्चिद् राजा इति तत्र उक्तं। ततः रश्मिदिवसाभिधानानि इति अग्रिमं सूत्रं पठितं। रश्मि इत्यादयः शब्दाः अत्र ये पठिताः सन्ति ते पुंसि भवन्ति। रश्मिर्मयूखः दिवसोघस्रः इति उदाहरणं पठितं। ततः दीधितिः स्त्रियाम् इति रश्मिवाचकत्वम् अस्ति यदि
तर्हि अपि अयं शब्दः स्त्रीलिङ्गे भवति, पूर्वस्य अयम् अपवादः भवति। अतः अत्र दीधितिः इति स्त्रीलिङ्गे एव अवगन्तव्यं। तदनन्तरं दिनाहनि नपुंसके इति सूत्रं पठितं। दिनशब्दः अहं शब्दश्च नपुंसकलिङ्गे भवति इति तत्र ज्ञातं। ततः मानाभिधानानि मानवाचकाः शब्दाः ये वर्तन्ते तेऽपि पुंलिङ्गे भवन्ति। कुडवः प्रस्थः इति सूत्रद्वयम् इति उदाहरणद्वयं तत्र दृष्टं। ततः द्रोणाढकौ नपुंसके च इति सूत्रं पठितं। द्रोणशब्दः आढकशब्दश्च नपुंसके अपि पुल्लिङ्गे अपि भवति, नपुंसकलिङ्गे अपि भवति। इदं द्रोणम् अयं द्रोणः इति तत्र उक्तं। ततः खारीमानिके स्त्रियाम् इति अग्रिमं सूत्रं पठितं। खारीशब्दः मानिकाशब्दः तत्र मानवाचकः अस्ति चेदपि स्त्रीलिङ्गे भवति इति पठितं। ततः दाराक्षतलाजासूनां बहुत्वञ्च इति अग्रिमं सूत्रं पठितं। तत्र दारादयः एते शब्दाः बहुवचने भवन्ति, स्त्रीलिङ्गे च भवन्ति, पुल्लिङ्गे च भवन्ति। इमे दाराः इति तत्र पठितं। तदनन्तरं नाड्यपजनोपपदानि व्रणाङ्गपदानि इति पठितं सूत्रं। तत्र नाम नाड्यादयः शब्दाः यदि व्रणादिपूर्वतया प्रयुज्यन्ते तदा एतेषां पुल्लिङ्गता भवति। अयं नाडी व्रणः अपाङ्गः जनपदः इति पठितं। व्रणादीनाम् उभयलिङ्गत्वेपि क्लीबनिवृत्त्यर्थं सूत्रमिदं भवति इति च तत्र उक्तम् इति एतावन्तः विशेषाः तत्र अस्माभिः पठिताः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। तत्र नाड्यपजनोपपदानि वर्णाङ्गपदानि अत्रोपपदशब्दः पूर्वपदपरो न तु तत्रोपपदम् इति तत्संज्ञकपरः तस्य प्राप्त्यभावात् क्लीबनिवृत्त्यर्थमिति नपुंसकाधिकारे मुखनयन इत्यादि वक्ष्यमाणसूत्रेण विवराभिधानत्वेन क्लीबत्वं प्राप्तं तन्निवृत्त्यर्थमित्यर्थः इति एतावत्पर्यन्तः व्याख्याभागश्च अस्माभिः गते पाठे पठितः। अयम् अस्माकं क्रमे लिङ्गानुशासनम् इत्येतस्य तत्र षष्ठः पाठः, किञ्च तत्रापि पुल्लिङ्गाधिकारः इति अवान्तरप्रकरणस्य चतुर्थः च पाठः गतपाठः प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे लिङ्गानुशासनम् इत्याख्यस्य प्रकरणस्य सप्तमः पाठः आरब्धः भवति। पञ्चमश्च पाठः अवान्तरप्रकरणस्य पुल्लिङ्गाधिकारस्य आरब्धः भवति। अग्रिमं सूत्रं वयम् अधुना अत्र पठामः। तत्र सूत्रं भवति एवं: मरुद्गरुत्तरदृत्विजः इति भवति। प्रथमाविभक्तेः बहुवचनान्तमिदं पदं भवति। तत्र प्रकृतसूत्रं प्रति पुमान् लिङ्गम् इति पदद्वयं च अनुवर्तते। तत्र सूत्रस्य अर्थः भवति नाम मरुतुशब्दः, गरुतुशब्दः, तरुतुशब्दः, ऋत्विज इति च शब्दः पुल्लिङ्गे भवति इति। मृङ् प्राणत्याग इति धातोः मृग्रो ऋतिः इत्यनेन उतिप्रत्ययान्ते मरुतुशब्दः सिद्धः भवति। गृनिकरणे इति धातोः मृग्रोरुतिः इत्यनेन उतिप्रत्यये सति गरुतुशब्दः सिद्धः भवति। ततश्च तरत् इति प्लवनसन्तरणयोः इति धातोः बाहुलकात् अधिप्रत्यये सति तरत् इति शब्दः सिद्धः भवति। ऋत्विज इति तत्र ऋतु इति उपपदे सति यजधातोः ऋत्विगदध्रिगसर्गद्दिगुषणिगञ्चु यजिगृञ्चाञ्च इति सूत्रद्वारा निपातनात् नाम क्विन् प्रत्ययस्य निपातनात् तत्र ऋत्विज इति शब्दः च सिद्धः भवति। प्रकृतसूत्रेण एतेषां पुल्लिङ्गता विधीयते इति। अयं मरुत् इति एकम् उदाहरणं दत्तम्, अन्यानि अपि उदाहरणानि सूत्रे दृष्टान्येव। अतः एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना पठामः। अग्रे उच्यते तत्र ऋषिराशिधृतिग्रन्थिकृमिध्वनिबलिकौलिमौलिरविकविकपि मुनयः इति भवति अग्रे सूत्रं। सूत्रे एकमेव पदम्, इतरेतरयोगद्वन्द्वः अत्र भवति।
ऋषि इत्यादयः शब्दाः अत्र भवन्ति पठिताः। पुमान् लिङ्गम् इति अधिकारद्वयमत्र सम्बध्यते। अपि च तत्र एते पुंसि स्युः इति सूत्रार्थः कृतः एव अस्ति। अयं ऋषिः, अयं राशिः, अयं धृतिः, अयं ग्रन्थिः, अयं कृमिः, अयं ध्वनिः, अयं बलिः इत्यादीनि उदाहरणानि भवन्ति। तत्र ऋषिकतौ इति धातोः इगुपधात् कित् इति औणादिकेन सूत्रेण इन् प्रत्ययः भवति, ऋषिशब्दः सिद्धः भवति। ततः अश धातोः अशिपणायोरुडाय लुकौ च इति सूत्रद्वारा इण प्रत्यये सति रुडागमये च सति उदावृद्धौ च सति राशिशब्दः सिद्धः भवति। तत्र धृति इत्यत्र दृङ् आदरे इति धातोः क्तिचिक्तौ च संज्ञायाम् इत्यनेन क्तिचि सति धृतिशब्दः सिद्धः भवति। ततः ग्रन्थि इत्यत्र ग्रथिकौटिल्य इति धातोः सर्वधातुभ्यः इन् इत्यनेन इन् प्रत्यये सति ग्रन्थिशब्दः सिद्धः भवति। ततः क्रमोपादविक्षेपे इति धातोः क्रमितमिष इत्यादि सूत्रद्वारा इन् प्रत्यये सति कृमिः इति शब्दः सिद्धः भवति। ततः ध्वनशब्दे इति धातोः तत्र खनिकष्यज्य इत्यादि उणादिसूत्रद्वारा इ प्रत्यये सति ध्वनिशब्दः सिद्धः भवति। बलदाने इति बलप्रापणे इति धातोः सर्वधातुभ्यः इन् इत्यनेन इन् प्रत्यये सति बलिशब्दः सिद्धः भवति। पुनश्च तत्र कौलिः इत्यत्र कुलस्य अदूरे भवः इत्यर्थे कुलशब्दात् सुदङ्गमादित्वात् उञ्छणकठजिलसेनिर्णे इत्यादि सूत्रद्वारा इञ प्रत्ययः भवति। आदिवृद्ध्यादिकं कृत्वा कौलिशब्दः सिद्धः भवति। मौलि इत्यत्रापि मूलस्य अदूरे भवः इति मुञ्छणकठजिलसेनर्ढे इत्यादि दीर्घसूत्रेण इञ प्रत्यये सति मौलिशब्दः सिद्धः भवति। रवि इत्यत्र रुङ्गतौ इति अथवा रुशब्दे इति धातोः इच इः इति सूत्रेण उणादिसूत्रेण इ प्रत्यये सति रविशब्दः सिद्धः भवति। ततः कुं शब्दे इति धातोः तत्र इच इः इत्यनेन इ प्रत्यये सति कविशब्दः सिद्धः भवति। ततः कपि चलने इति धातोः कुण्डिकम्प्योर्नलोपश्च इति सूत्रेण इन् प्रत्यये सति कपिशब्दः सिद्धः भवति। ततः मनज्ञाने इति धातोः मनेरुच्च इति सूत्रद्वारा इन् प्रत्यये सति मुनिः इति शब्दः सिद्धः भवति। इति सर्वेपि शब्दाः एते पुल्लिङ्गे प्रकृतसूत्रेण भवति। समीचीनम्। अयं ऋषिः इति मूले उक्तमेव। अग्रिमं सूत्रम् अधुना पठामः। तत्र अग्रे सूत्रं भवति ध्वजगजमुञ्जपुञ्जाः एते पुंसि नाम ध्वजादिनाम इतरेतरयोगद्वन्द्वः भवति। तत्र ध्वजगजमुञ्जपुञ्ज इति चत्वारः शब्दाः अत्र विवक्षिताः पठिताः वर्तन्ते सूत्रे। अत्र पुमान् लिङ्गम् इत्यनयोः अधिकारः भवत्येव। पुल्लिङ्गे एते शब्दाः सन्ति। ततः ध्वज इत्यत्र ध्वजगतौ इति धातोः पचाद्यचि ध्वजशब्दः सिद्धः भवति। गज इति गजमदने इति धातोः पचाद्यचि सति गजशब्दः सिद्धः भवति। ततः मुजि अथवा तदेव इदित्वान्नुं भवति। मुञ्जधातोः पचाद्यचि सति मुञ्ज इति शब्दः च सिद्धः भवति। प्रकृतसूत्रेण तत्र पुल्लिङ्गता विधीयते इति विशेषः। ततः अग्रिमं सूत्रम् अत्र भवति। अग्रे पठ्यते तत्र हस्तकुन्तान्तव्रातवातदूतधूर्तसूतच्यूतमुहूर्ताः इति सूत्रं भवति। हस्तादीनां प्रकृते इतरेतरयोगद्वन्द्वः भवति। किञ्च तत्र पुमान् लिङ्गम् इति एतद् अधिकारद्वयम् अनुवर्तते। सूत्रस्य अर्थः तदेव पुल्लिङ्गे ते शब्दाः भवन्ति इति कृत्वा एते पुंसि सम्यक् इत्यस्ति। अतः प्रकृते हसे हसने नाम हस्त इत्यत्र हसे हसने इति धातोः हसि मृगृति उणादिसूत्रद्वारा तन्प्रत्यये सति हस्तशब्दः सिद्धः भवति। पुनः कुन्तः इत्यत्र कुं शरीरम् उनत्ति इति विग्रहे कुपूर्वकात् उन्द इति धातोः बाहुरुकात् प्रत्यये सति कुन्त इति शब्दः सिद्धः भवति। ततः अन्तः इत्यत्र अतिबन्धने इदित्वान्नुं भवति। तस्मात् घञ् प्रत्यये सति अन्तशब्दः सिद्धः भवति। ततः व्रातः इति व्रत
इत्यस्मात् शब्दात् मुण्डमिश्रश्लक्षणं तत्र सत्यापपाशरूपवीणा इत्यादि सूत्रद्वारा तेन न मुण्डमिश्रश्लक्षणलवणव्रतवस्त्रहलकलकृततुस्तेभ्यो णिचितेन णिचि पुनः ण्यन्तात् अकर्तरिचकारके संज्ञायाम् इत्यनेन घञ् प्रत्यये निलोपे च सति व्रातशब्दः सिद्धः भवति। वायु इत्यत्र वागतिगन्धनयोः इति धातोः हस्ति मृगृ इत्यादि सूत्रद्वारा तन् प्रत्यये सति तत्र वात इति शब्दः सिद्धः भवति। दुगतौ दूत इत्यत्र दुगतौ इति धातोः दुतनिभ्याम् इति सूत्रद्वारा क्तप्रत्यये सति पुनः धातोः तेनैव सूत्रेण दीर्घे सति दूत इति शब्दः सिद्धः भवति। धूर्त इति तत् धुर्विहिंसायाम् इति धातोः क्तप्रत्यये सति वकारलोपे उपतः दीर्घे च सति धूर्तशब्दः सिद्धः भवति। शू प्रेरण इति धातोः तत्र क्तप्रत्यये सति सूत इति शब्दः सिद्धः भवति। ततः चूषपाने इति धातोः क्तप्रत्यये सति प्रचोदरादित्वात् तत्र नाम षकारलोपे सति च्यूत इति शब्दः सिद्धः भवति आम्रार्थे। ततः मुहूर्तशब्दविषये तत्र मूले उच्यते अमरस्तु मुहूर्तो स्त्रियाम् इत्याह इति कथयति एवं खलु। अयं मुहूर्त इति यः शब्दः वर्तते सः तु अस्त्रियां नाम नपुंसकलिङ्गे अपि भवति पुल्लिङ्गे अपि भवति इति अर्थः। तत्र हुर्च्छाकौटिल्ये हुर्च्छ इति धातोः बाहुलकात् औणादिकसूत्रं तत्र ऐ घृषिभ्यः क्तः इति सूत्रद्वारा क्तप्रत्यये सति धातोः मुट इति आगमः भवति। राल्लोपः इत्यनेन छ इत्येतस्य लोपः भवति मुहूर्त इति शब्दः सिद्धः भवति। प्रकृतसूत्रेण तु तत्र पुल्लिङ्गता भवति। एवम् एतेषां सर्वेषामपि शब्दानां प्रकृतसूत्रेण पुल्लिङ्गता भवति परन्तु मुहूर्तशब्दविषये अत्र लिङ्गद्वयत्वम् उच्यते। स्त्रीलिङ्गेतरलिङ्गम् अस्य मुहूर्तशब्दस्य भवति नाम पुल्लिङ्गम् अपि अत्र भवति नपुंसकलिङ्गमपि अत्र भवति। व्याख्याता कथयति अमरस्त्विति एवञ्च तन्मते अर्धर्चादिष्वयं द्रष्टव्यः। उभयलिङ्गता यदि अत्र वक्तव्या तर्हि अमरकोशकारस्य मते अर्धर्चादिगणे अस्य अन्तर्भावः कर्तव्यः इति भावः सम्यक् इति अयमस्ति अत्र कश्चन विशेषः। अधुना वयम् अग्रिमं सूत्रमत्र पठामः। तत्र अग्रिमं सूत्रं भवति हस्तकुन्तान्त नैव इदं तु पठितम् अग्रे भवति षण्डे इत्यादि सूत्रं पठनीयं खलु। षण्डमण्डकरण्डभरण्डवरण्डतुण्डगण्डमुण्डपाषण्डशिखण्डाः एते शब्दाः षण्डादयः अत्र भवन्ति। एतेषाम् इतरेतरयोगद्वन्द्वः भवति। एते अपि पुल्लिङ्गे भवन्ति अतः पुमान् लिङ्गम् इति अधिकारद्वयमत्र अनुवर्तते सम्यक्। एवं तर्हि तत्र षणुदाने इति धातोः ञन्ताड्डः इति औणादिकसूत्रद्वारा डप्रत्यये सति षण्डः इति शब्दः सिद्धः भवति। मनज्ञाने इति धातोः ञन्ताड्डः इत्यनेन डप्रत्यये सति मण्ड् इति शब्दः सिद्धः भवति। तत्र कृधातोः अण्डन् कृसृभृवृणः इति धातोः इति सूत्रद्वारा अण्डन् प्रत्यये सति करण्ड् इति शब्दः सिद्धः भवति। भरण्ड इत्यत्र भृधातोः तदेव औणादिक तत्र अण्डन् इति प्रत्यये सति तत्र तदेव अण्डन् कृसृभृवृणः इति सूत्रद्वारा अण्डन् प्रत्यये सति तत्र भरण्ड इति शब्दः सिद्धः भवति। ततः वरण्ड इत्यत्र वृधातोः तेनैव सूत्रेण औणादिसूत्रं यत् गतसूत्रस्य साधनाय स्वीकृतम् अरण्डप्रत्यये सति वरण्डशब्दः सिद्धः भवति। पुनः तुण्ड इति तुडितोडने इति धातोः पचाद्यचि शब्दः सिद्धः भवति। पुनः गण्ड इति गडिवदनैकदेशे इति धातोः तत्र पचाद्यचि सति गण्डशब्दः सिद्धः भवति। पुनः मुडिखण्डने इति धातोः अकृतरिचकारके संज्ञायाम् इत्यनेन घञ् प्रत्यये सति मुण्डशब्दः सिद्धः भवति। पाषण्ड इत्यत्र पापं सनोति इति विग्रहे तत्र षणुदाने इति सूत्र इति धातोः ञन्ताड्डः इत्यनेन डप् प्रत्यये सति ततः पृषोदरादित्वात्
सकारस्य षकारादेशादिकं कृत्वा पाषण्ड इति शब्दः सिद्धः भवति इति। ततः शिखण्डः इति शिखिना अम्यते इति विग्रहे तत्र अमगत्यादिषु नाम शिख इति उपपदे सति अमगत्यादिषु इति धातोः न्यन्ताड्ड इत्यनेन प्रत्यये सति शिखि इति उपपदे एवं शिखि इति इकारान्ते उपपदे सति तत्र यन्ताड्डः इत्यनेन डप् प्रत्यये सति शिखि अण्ड इति अवस्थायां शकन्धुहादिषु पररूपं वाच्यम् इत्यनेन पररूपे सति शिखण्ड इति शब्दः सिद्धः भवति। ततः प्रकृतसूत्रेण सर्वेषामपि येषां शब्दानां पुल्लिङ्गता वक्तव्याः अयं षण्डः इत्यादि सूत्रैः। ततः अग्रिमं सूत्रं वयम् अधुना पठामः। अग्रे सूत्रं भवति वंशांशपुरोडाशाः इति। वंशशब्दः अंशशब्दः पुरोडाशशब्दश्च पुल्लिङ्गे भवति। तत्र तदेव नाम पुमान् लिङ्गम् इति द्वयोः अनुवर्तनम् अस्ति। तत्र अयं वंशः वशकान्तो इति धातोः आच्छि इदं घञ् इति प्रत्ययः भवति। ततः आच्छी नद्योर्नुम् इति नुम नाम योगविभागद्वारा अत्र नुम् उच्यते, नुम् लभ्यते, तस्य नुमः एव अनुस्वारः भवति, वंश इति श्रूयते। ततः अंश इत्यत्र अंशविभाजन इति धातोः घञ् प्रत्यये सति अंशशब्दः सिद्धः भवति। पुरोडाशशब्दविषये कथयति किं भवव्याख्यानयोः प्रकरणे पौरोडाशपुरोडाशातिष्ठन् इति विकारप्रकरणे पुरोडाशपौरोडाशाष्ठन् इति विकारप्रकरणे व्रीहेः पुरोडाशे इति च निपातनात् प्रकृतसूत्रे एव निपातनाद् वा दस्य डत्वं नाम पुरोडाश इत्यत्र तत्र द मूले भवति, तस्य डत्वं भवति। पुरोडाशभुजामिष्टम् इति माघः तत्र प्रयोगः अपि दर्शितः। नाम अत्र पुरा दास्यते इति विग्रहे सति पुरसिति उपपदे सति दाशृदाने इति धातोः कर्मणि घञ् प्रत्ययः भवति। तदेव तत्र किमुक्तं नाम भवार्थक भवव्याख्यानयोः नाम भवार्थे तत्र व्याख्यानार्थे च नाम भवव्याख्यानयोः प्रकरणे नाम भवार्थप्रकरणे व्याख्यानप्रकरणे च प्रकृते पौरोडाशपुरोडाशाष्ठन् इति सूत्रेण ष्ठन् प्रत्ययः विहितः भवति। तदस्माभिः पूर्वं पठितं वर्तते, एवं खलु। अतः तत्र वस्तुतः पुरो दाश् घञ् अतः तत्र दकारस्य स्थाने डकारः प्रकृतसूत्रेण निपातनात् भवति। निपातनस्य त्रयः प्रकाराः उक्ताः। पौरोडाशपुरोडाशातिष्ठन् इति व्रीहेः पुरोडाशे अथवा प्रकृतसूत्रे एव पठनसामर्थ्यात् दकारस्य डकारः भवति इति भावः। प्रकृतसूत्रेण तु पुल्लिङ्गता भवति इति अत्र अवगन्तव्यं। सम्यक्। पुरोडाशभुजाम् इष्टम् इति माघप्रयोगः अपि अत्र दर्शितः इत्येव अत्र विशेषः भवति सूत्रे। ततः अनन्तरं वयं सूत्रं पठामः। अग्रिमं सूत्रं भवति ह्रदकन्दकुन्दबुद्बुदशब्दाः इति अस्ति। ह्रदशब्दः कन्दकुन्दबुद्बुद एते शब्दाः अपि पुल्लिङ्गे भवन्ति पुमान् लिङ्गम् इति अधिकारद्वयस्य अनुवर्तनात्। अयं ह्रदः इति एकम् उदाहरणं कथयति। तत्र ह्राद अव्यक्ते शब्दे इति धातोः पचाद्यचि सति प्रशोदरादित्वात् तत्र आकारस्य ह्रस्वः अकारः ह्रदशब्दः सिद्धः भवति सरोवरार्थे। ततः कदि आह्वाने रोदने च इति कन्दधातोः पचाद्यचि सति घञ् वा सति कन्दशब्दः सिद्धः भवति। कुन्द इत्यत्र कुं पृथिवीं दायति द्यति वा इति अर्थे कु इति उपपदे सति दैपशोधने इति धातोः अथवा दो अवखण्डने इति धातोः आतोपसर्गे कः इत्यनेन कप्रत्ययः भवति। ततः आकारलोपादिकं कृत्वा कुन्द इति शब्दः सिद्धः भवति। बुद्बुदः बुद् इति नाम तत्र बुद् इति अव्यक्तं ध्वनिं करोति इति अर्थे तत्र बुद् इति उपपदे सति
उबुन्दिर् अर्थात् बुन्द निशामन इति धातोः मूलविभुजादित्वात् कप् प्रत्यये सति तत्र नकारलोपः च भवति। बुधबुध इति शब्दः सिद्धः भवति। शब्दः इति शप आक्रोश इति धातोः शाशपिभ्यां ददनौ इति सूत्रद्वारा दन् प्रत्यये सति शब्दः सिद्धः, नाम शब्दः सिद्धः भवति इति भावः। सर्वे शब्दाः इति पुल्लिङ्गे भवन्ति प्रकृतसूत्रद्वारा, हृदकन्दे इत्यादि सूत्रद्वारा। सम्यक् इति अयम् अत्र भवति विशेषः। अग्रिमं सूत्रम् अधुना वयं पठामः। अर्घ पथि मथि ऋभुक्षि स्तम्भनितम्बपूगाः। पुनः पठामि। अर्घ पथि मथ्युभुक्षि स्तम्भनितम्बपूगाः। समीचीनं। तर्हि अर्घ इति शब्दः, पथिन् इति शब्दः, मथिन्, ऋभुक्षिन्, स्तम्भ, नितम्ब, पूग एते शब्दाः च अपि पुल्लिङ्गे भवन्ति। अयमर्घः इति तत्र उच्यते। समीचीनं। ततः तत्र अर्ह्यते अनेन इति अर्थे अर्ह धातोः हरश्च इत्यनेन सूत्रेण घञ् प्रत्यये सति पुनः धातोः हकारस्य न्यङ्क्वादिषु च इत्यनेन कुत्वेन घकारे सति अर्घ्य इति सिद्धः भवति। तत्र अर्घ इति शब्दः खलु, अर्घ इति शब्दः सिद्धः भवति, न तु अर्घ्य इति। सम्यक्। तत्र पथे गतौ इति धातोः बाहुलकात् इनि प्रत्यये सति पथिन् इति शब्दः सिद्धः भवति। पन्थाः इत्यत्र मन्था इत्यत्र मन्थविलोडने धातोः औणादिकमन्थसूत्रात् इनीति प्रत्यये सति मथिन् इति शब्दः मूलतः सिद्धः भवति। ऋभुक्षाः इत्यत्र ऋभवः क्षीयन्ति अत्र इति विग्रहे ऋभु इति उपपदे सति क्षीनिवासगत्योः इति धातोः अन्येष्वपि दृश्यते इति सूत्रद्वारा तत्र अन्येभ्योऽपि दृश्यते इति वार्तिकेन, नाम अस्मिन् सूत्रे पठितेन वार्तिकेन डप् प्रत्ययः भवति। ततः टिलोपादिकं कृत्वा ऋभुक्ष इति शब्दः सिद्धः भवति। ततः ऋभुक्षः अस्य अस्ति इति अर्थे अद इनिठनौ इत्यनेन इनि प्रत्यये सति ऋभुक्षिन् इति शब्दः सिद्धः भवति। स्तम्भ इत्यत्र तत्र निवृत्तौ इति धातोः तत्र स्थस्तम्भो बजवकौ इति उणादिसूत्रद्वारा अम्बच् इति प्रत्ययः भवति। स्तम्भ इति शब्दः सिद्धः भवति। नितम्ब इत्यत्र निपूर्वकात् तम्बगतौ इति धातोः पचाद्यचि नितम्ब इति शब्दः सिद्धः भवति। ततः पूग इति पूञपवन इति धातोः छापूखडिभ्यः कित् इति औणादिकसूत्रद्वारा गन् प्रत्यये सति पू इति शब्दः सिद्धः भवति। सर्वेषामपि शब्दानां प्रकृते पुल्लिङ्गता अर्घपथि इत्यादि पठितेन सूत्रेण अवगन्तव्या। ततः अग्रिमं सूत्रमत्र द्रष्टव्यम्। तत्र पल्लव प्लवल कफ, पुनः वदामि, पल्लव प्लवल कफ रेफकटाह निर्व्यूह मठमणितरङ्गतुरङ्ग गन्धस्कन्ध मृदङ्गसङ्गसमुद्र पुङ्खाः एते शब्दाः अपि पुल्लिङ्गे भवन्ति। पुमान् लिङ्गम् इति अनयोः द्वयोः अधिकारवशात्। अतः प्रकृते मूले उक्तवान्, एकम् उदाहरणं दत्तवान्, अयं पल्लव इत्यादि, नाम इत्यादि शब्दद्वारा तत्र अस्य अन्यानि उदाहरणानि यानि सन्ति तत्रापि पुल्लिङ्गता ज्ञातव्या। सम्यक्। तत्र पत् इति पादवाचकः पत् इति शब्दः अस्ति। तस्मिन् उपपदे सति लूञ्छेदने इति धातोः ऋदोरपित्यनेन सूत्रेण अपप्रत्यये सति धातोः गुणे अवादेशे च सति तत्र पतलव इत्यवस्थायां तोर् इत्यनेन तकारस्य लत्वे सति तोर् पल्लव इति शब्दः सिद्धः भवति। पल्वल इति अस्ति, तत्र सरसः एव नाम भेदः भवति। अयं पलगतौ इति धातोः सासनि वर्ण सानसि वर्ण इत्यादि उणादिसूत्रद्वारा वलच् प्रत्ययः भवति। पल्वल इति शब्दः सिद्धः भवति। ततः कफ इति अग्रिमः शब्दः भवति। केन जलेन फलति इति अर्थे तत्र फलनिष्पत्तौ इति, नाम कपूर्वकतया
फलनिष्पत्तौ इति धातोः अन्येभ्यो दृश्यते इत्यनेन डप् प्रत्यये सति टिलोपादिकं कृत्वा कफशब्दः सिद्धः भवति। ततः रेफ इति तत्र वर्णवाचकः यः र भवति तस्मात् रादिफ इति वार्तिकेन इफु प्रत्यये सति रेफ इति शब्दः सिद्धः भवति। ततः कटाः इत्यत्र कटेन अतिशयेन आहन्यते इति विग्रहे आङ्पूर्वकात् हन् इति धातोः अन्येष्वपि दृश्यते इत्यत्र पठितेन अन्येभ्यो दृश्यते इति वार्तिकद्वारा डप् प्रत्यये सति टिलोपे सति समासादिकं कृत्वा कटाः इति शब्दः सिद्धः भवति। ततः तत्र निर्व्यूह इति वर्तते, द्वाराद्यर्थे प्रयुज्यते। निर्पूर्वकात् विपूर्वकात् च ऊह धातोः युगपदज्ञाप्रीगिरः इत्यनेन कप्रत्यये सति निर्व्यूह इति शब्दः सिद्धः भवति। एवं खलु। ततः अग्रे मठ इति शब्दः अस्ति खलु। मठ मदनिवासयोः इति धातोः हलश्च इति सूत्रेण घञ् प्रत्यये सति अयं शब्दः सिद्धः भवति। मणि इति मणशब्दार्थः इति धातोः सर्वधातुभ्य इन् इति सूत्रद्वारा इन् प्रत्यये सति सिद्ध्यति। तरङ्ग इति तृप्लवनसन्तरणयोः इति सूत्रेण इति धातोः तरत्यादिभ्यश्च इति सूत्रद्वारा अङ्गच प्रत्यये सति सिद्ध्यति। तुरङ्ग इति तत्र तुरत्वरणे इति धातोः घञर्थे कविधानं नाम तुरेण त्वरया वा गच्छति इति विग्रहे तत्र तुरशब्दः सिद्धः भवति। तुरत्वरणे इति धातोः घञर्थे कविधानम् इत्यनेन कप्रत्ययान्तः। तस्मिन् उपपदे सति गम् धातोः अन्येभ्यो दृश्यते इत्यनेन डप् प्रत्यये सति तुर् इति शब्दः सिद्धः भवति। निपातनादेव प्रकृते तत्र मुमागमः अवगन्तव्यः भवति। ततश्च गन्ध इत्यत्र गन्ध अर्दने इति धातोः तत्र पचाद्यचि सति गन्धशब्दः सिद्धः भवति। ततः स्कन्ध इत्यत्र स्कदिरगतिशोषणयोः इति धातोः तत्र घञ् प्रत्यये सति स्कन्ध इति शब्दः सिद्धः भवति। पृषोदरादित्वात् दकारस्य धकारः अत्र अवगन्तव्यः भवति। मृदङ्ग इत्यत्र मृदक्षोदे इति धातोः विडादिभ्यः कितिति सूत्रद्वारा औणादिकेन इति औणादिकसूत्रद्वारा अङ्गजप्रत्यये सति मृदङ्ग इति शब्दः सिद्धः भवति। ततः सङ्ग इत्यत्र षञ्जसङ्गे इति धातोः भावे घञ् प्रत्ययद्वारा सङ्ग इति सिद्धं भवति। समुद्ग इत्यत्र सम उत् इति पूर्वकात् गम् धातोः अन्येष्वपि दृश्यते इति वार्तिके पठितेन अन्येभ्यो दृश्यते अन्येष्वपि दृश्यते इत्यत्र इति सूत्रे पठितेन वार्तिकेन अन्येभ्योऽपि दृश्यते इति सूत्रेण डप् प्रत्यये सति समुद्गशब्दः सिद्धः भवति। टिलोपादिकम् अवगन्तव्यं भवति। तत्र पुमांसं खनति इति विग्रहे पुंस इति उपपदे खनु अवधारण इति धातोः अन्येष्वपि दृश्यते इत्यत्र पठितेन अन्येभ्योऽपि दृश्यते इति वार्तिकेन डप् प्रत्यये सति पुङ्ख इति शब्दः सिद्धः भवति। एतेषां सर्वेषामपि शब्दानां पल्लवे इत्यादि सूत्रद्वारा पुल्लिङ्गता ज्ञातव्या इति। अधुना अस्य पुल्लिङ्गाधिकारस्य अन्तिमं सूत्रं वयं पठामः। तत्र सूत्रं वर्तते सारथ्यतिथि कुक्षि वस्ति पाण्यञ्जलयः इति। सारथि अतिथि कुक्षि वस्ति पाणि अञ्जलि एते शब्दाः पुंसि भवन्ति पुमान् लिङ्गम् इति अधिकारस्य अत्र अनुवर्तनात्। समीचीनम्। एते तत्र मूले उक्तम् अयं सारथिः इति। सारथि इत्यत्र तत्र सर्ति अश्वान् इत्यत्र सृधातोः सर्तेर्णिच् इति सूत्रद्वारा घथिन् प्रत्ययः भवति। घथिन् प्रत्ययः एवं खलु। तस्य अथि इति अवशिष्यते। पुनश्च सृ इति धातोः तत्र वृद्धिः भवति अचुन्यणि इत्यनेन सारथि इति शब्दः सिद्धः भवति। अन्तर्भावत्रिण्यर्थः अत्र धातोः च भवति। तथा अतिथिः अतति निरन्तरं गच्छति तिथिं विना इति विग्रहे सति अतसातत्यगमने इति धातोः ऋतन्यञ्ज इति औणादिसूत्रद्वारा इथिन् प्रत्यये सति अयं शब्दः सिद्धः भवति। पुनश्च कुक्षि इत्यत्र विचारयामश्चेत् कुशनिष्कर्षे इति धातोः प्रुषि कुषि शुषिभ्यः क्षिः इत्यनेन क्षि प्रत्यये सति कुक्षि शब्दः सिद्धः भवति। ततः तत्र षत्वम् आदेशप्रत्ययोः पुनः
षडहोकः सि ततः आदेशप्रत्ययोः इत्यादिकं सर्वं द्रष्टव्यं। ततः वस्ति इत्यत्र वसति मूत्रम् अत्र इति विग्रहे वसधातोः वसे स्तिः इति औणादिप्रत्ययद्वारा औणादिसूत्रद्वारा तिप्रत्यये सति वस्ति शब्दः सिद्धः भवति। ततः पाणि इत्यत्र पणव्यवहारे स्तुतौ च इति सूत्रद्वारा अशिपणायो रुडाय लुकौ च इति औणादिकेन सूत्रेण इणप्रत्यये सति तत्र पाणिः इति शब्दः सिद्धः भवति। ततः अञ्जलिः इत्यत्र अञ्जु व्यक्तिमरक्षणकान्तिगतिषु इति अञ्ज इति धातोः तत्र ऋतन्यञ्ज इति औणादिसूत्रद्वारा अलिच् प्रत्यये सति अञ्जलि इति शब्दः तत्र साध्यते इति विशेषः। अतः सर्वेपि एते शब्दाः पुल्लिङ्गे ज्ञातव्याः। अयं सारथिः इति एकमेव उदाहरणं मूले दत्तम्, अन्ये तु स्वयम् अस्माभिः ज्ञातव्याः। ततः उच्यते इति पुल्लिङ्गाधिकारः, व्याख्यायामपि उच्यते इति लिङ्गानुशासने पुल्लिङ्गाधिकारः अत्र सम्पन्नः भवति। एवञ्च पुल्लिङ्गाधिकारस्य अयं पाठः पञ्चमः पाठः, अवान्तरपाठः एषः पञ्चमः पाठः अत्रैव अस्माकं क्रमे सम्पन्नः भवति। अधुना वयं तत्र अग्रिमस्य अधिकारस्य आरम्भं कुर्मः। तत्र कथयन्नस्ति अग्रे ग्रन्थकारः नपुंसकाधिकारः, अथ नपुंसकाधिकारः इति अपि वक्तुं शक्नुमः। अथ शब्दस्य तत्र प्रकरणारम्भे मङ्गलपरतया अस्माभिः प्रयोगः दृश्यते एव, आरम्भार्थे वा समीचीनम्। अपि च नपुंसकाधिकारः यः अधुना अस्माभिः पठ्यते तस्य अवान्तरप्रकरणस्य अस्य नपुंसकाधिकाराख्यस्य प्रथमः पाठः अस्मत्क्रमे प्रचलति, अधुना आरभ्यते। तत्र आदौ अधिकारसूत्रं यद् वर्तते तत्सूत्रम् अस्माभिः पठनीयं वर्तते। नपुंसकम् इत्युच्यते, उच्यते अधिकारोऽयम्, अयम् अधिकारः वर्तते न वा। तत्र अक्षमिन्द्रिये इति सूत्रमग्रे पठिष्यते, तावत् पर्यन्तम् अस्य अधिकारः भवति। अन्तिमं सूत्रम् अस्य नपुंसकाधिकारस्य भवति, तावत् पर्यन्तम् अयम् अधिकारः अन्तर्भवति इति भावः। इतः अग्रे ये शब्दाः वक्ष्यन्ते ते नपुंसकलिङ्गे भवन्ति अस्मिन् अधिकारे। क्वचित् अपवादाः तु भवन्ति एव, तांश्च वयं तत्र पश्यामः एव। सम्यक्। ततः अग्रिमं सूत्रमधुना पठामः। अग्रे सूत्रं भवति भावे ल्युडन्तः इति। तत्र भावे इति सप्तमी विभक्तेः एकवचनान्तं पदं भवति। ल्युडन्तः इति प्रथमा विभक्तेः एकवचनान्तं पदं भवति। ल्युट् अन्ते यस्य सः ल्युडन्तः इति भवति। सम्यक्। प्रकृते लिङ्गम् इति तु अनुवर्तते एव, नपुंसकम् इत्यस्यापि अनुवृत्तिः भवति। ततः अर्थः स्पष्टः एव अस्ति, नाम भावे विहितः यः ल्युट् प्रत्ययः तस्य अत्र नपुंसकलिङ्गता भवति इति। व्याख्याता किं कथयति तदपि पश्यामः। इदञ्च सूत्रं यद्यपि नपुंसके भावे क्तः ल्युट् च इत्यनेन गतार्थं तथापि स्पष्टार्थम् उपात्तम्। एवं खलु, नपुंसके भावे क्तः ल्युट् च, ततः नपुंसके इत्यस्य अनुवर्तनं भवत्येव खलु। ततः अष्टाध्यायी सूत्रेणैव अत्र लिङ्गनिर्णयः उक्तः भवति, तेनैव अत्र नाम तत्र गतार्थता भवति। तथापि अत्र स्पष्टार्थम् उपात्तं, नाम उपात्तं नाम गृहीतं, नाम अत्र पठितं, लिङ्गानुशासनं क्रियमाणम् एव अस्ति, अतः तस्यापि अत्र ग्रहणं कुर्मः इति धिया। एवम् अन्तग्रहणं चेति बोध्यम्, अन्तग्रहणमपि तथैव प्रकृते वर्तते इति।
खलु। यतः अपेक्षा नास्ति, गतार्थता सूत्रान्तरैरेव भवति इति भावः। सम्यक्। हसनम् इति उदाहरणं दत्तं। हसधातोः प्रकृते ल्युट् चैत्यनेन ल्युट् प्रत्ययः भवति, तस्य अनादेशे सति हसन इति शब्दः सिद्धः भवति इति। प्रत्युदाहरणमत्र चर्च्यते। भावे किं ततः उच्यते पचनोऽग्निः इति। अत्र यः पचधातोः तत्र यः ल्युट् प्रत्ययः विहितः वर्तते, सः करणाधिकरणयोश्चैत्यनेन सूत्रेण, नाम पच्यते अनेन इति विग्रहे पचधातोः करणाधिकरणयोश्चैत्यनेन करणे ल्युट् विहितः वर्तते। अतः अयं भावे नास्ति इति कृत्वा प्रकृते अयं प्रयोगः पुल्लिङ्गे नपुंसकलिङ्गेन, परन्तु पुल्लिङ्गे भवति। पचनः अग्नि इत्येतस्य विशेषणभूतः। एवं खलु। ततः इद्मप्रव्रश्चनः कुठारः इति व्याख्याता कथयति। अत्र करणे ल्युट् इति उच्यते। नाम इद्मः प्रवृश्च्यते अनेन इति विग्रहे ओवृश्चु छेदने धातोः तत्र करणाधिकरणयोश्चित्यनेन ल्युट् प्रत्ययः यः विहितः वर्तते, सः करणे अर्थे वर्तते इति कृत्वा प्रकृते अपि इद्म प्रव्रश्चनः इत्यत्र नपुंसकता न भवति, परन्तु पुल्लिङ्गता एव भवति इति भावः। एवं खलु। पुल्लिङ्गता च नोपधः इति सूत्रं पूर्वं पठितम् एव वर्तते, तेन अत्र वक्तुं ज्ञातुं शक्यते। अस्तु इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना पठामः। अग्रे सूत्रं भवति निष्ठा च इति। तत्र निष्ठा इति प्रथमाविभक्तेः एकवचनान्तं पदं भवति। च इति च प्रकृते अव्ययपदं भवति। तत्र प्रकृतसूत्रे भावे लुडन्तः इत्यतः भावेत्यनुवर्तते। नपुंसकमिति अधिकारः तु अस्ति एव, लिङ्गम् इति अधिकारः चापि अत्र सम्पद्यते। मूले कथयति भावे या निष्ठा तदन्तं क्लीबं स्यात् इति। सम्यक्। व्याख्याता कथयति अत्र निष्ठपदं क्तस्य बोधकम्। इदमपि नपुंसके भावे क्तः इत्यनेन गतार्थं प्रत्ययग्रहणे तदन्तस्य ग्रहणं भवति इति भावः। सम्यक्। अस्तु। तर्हि प्रकृते हस् इति हसितं गीतम् इति रूपद्वयं दत्तमस्ति खलु। हस् इति धातु हसे हसन् इति अकर्मकः भवति। अतः तस्मात् विहितः नपुंसके भावे क्तः इत्यनेन यः प्रत्ययः क्तप्रत्ययः सः नाम भावे भवति, अपि च नपुंसकलिङ्गता अत्र शब्दस्य भवति। अतः हसितशब्दः सिद्धः भवति। ततः गीतम् इत्यत्र गै शब्दे इति धातोः नपुंसके भावे क्तः इत्यनेन क्तप्रत्ययः सति, ततः गुमास्थकापचः इति इत्यनेन धातोः अकारस्य ईत्वे च सति गीत इति शब्दः सिद्धः भवति। शब्दद्वयस्यापि प्रकृते निष्ठा च इति सूत्रद्वारा नपुंसकता भवति इति भावः। समीचीनम्। अग्रे सूत्रं पठामः। त्वष्ण्यौ तद्धितौ इत्युच्यते। तत्र त्वश्च श्यञ्च त्वषञौ तयोः नैव इतरेतरयोगद्वन्द्वः तावदेव। त्वश्च श्यञ्च त्वषञौ तद्धितौ इति द्विवचनान्ततां तु भजते एव। ततः तत्र भावे लुडन्तः इत्यस्मात् सूत्रात् भावे इत्यनुवर्तते। ततश्च तत्र नपुंसकं लिङ्गम् इति अधिकारद्वयमत्र सम्बध्यते। सूत्रस्य अर्थः भवति भावार्थे विहितः तद्धितप्रत्ययः यः त्व इति, अपि च यः श्ञै तदन्तशब्दः नपुंसकलिङ्गे भवति इति भावः। शुक्लत्वं शौक्ल्यम् इति उक्तम्। एवं खलु। अतः प्रकृते शुक्लस्य भावः इत्येतस्मिन् अर्थे तस्य भावस्त्वतलो इत्यनेन त्वप्रत्ययः भवति। शुक्लत्व इत्यत्र प्रकृतसूत्रद्वारा नपुंसकलिङ्गता भवति। ततः नपुंसकलिङ्गाश्रितानि विभक्तिकार्याणि भवन्ति। सोः अम् इत्यादिकं। शौक्ल्यम् इत्यत्रापि विग्रहः तथैव शुक्लस्य भावः इति अर्थे गुणब्राह्मणादिभ्यः कर्मणि चैत्यनेन शै प्रत्ययः भवति।
तथा शयि प्रत्यये सति आदिवृद्ध्यादिकं कृत्वा शौक्ल्य इति शब्दः सिद्धः भवति। समीचीनं। मूले तत्र किं कथयति चेत् शयः षित्वसामर्थ्यात् स्त्रीत्वम् इति कथयति। वस्तुतः अयं विषयः शुक्लशब्दविषये अपि वक्तव्यः। श्ञै इति तत्र षित् वर्तते, एवं खलु। षित्करणसामर्थ्यात् वर्तते। षिद्गौरादिभ्यश्च इत्यनेन तत्र ङीष् इति प्रत्ययः भवति। शौक्ल्य इ ततः यस्य इत्यनेन अकारलोपः भवति, ततः हलस्तद्धितस्य इत्यनेन अकारलोपः अपि भवति। शौक्ली इत्यपि प्रयोगः भवति। सम्यक्। अन्यथा षित्करणं व्यर्थं भवति। षित्करणसामर्थ्यादेव प्रकृते स्त्रीलिङ्गता अपि भवति इति उच्यमानं वर्तते शयः पक्षे, एवं खलु। एवमेव चातुर्यं चातुरी इत्यस्ति, चतुरस्य भावः इत्येतस्मिन् अर्थे तदेव गुणवचनं ब्राह्मणादिभ्यः कर्मणि च इत्यनेन शयि प्रत्यये सति चातुर्य इति शब्दः सिद्धः भवति। पक्षे षिद्गौरादिभ्यश्च इत्यनेन ङीषि सति चातुरी इति च शब्दः सिद्धः भवति। एवमेव उक्तं सामग्र्यं सामग्री, एवं खलु। समग्रस्य भावः इत्येतस्मिन् अर्थे गुणवचनं ब्राह्मणादिभ्यः कर्मणि च इत्यनेन शयि प्रत्ययः भवति। सामग्र्य इति सिद्धं भवति। ततः त्वष्यौ तद्धितौ इत्यनेन अत्र पुल्लिङ्गता तु सर्वत्र क्षन्तव्य, नपुंसकलिङ्गता तु सर्वत्र भवत्येव, परन्तु पक्षे अत्र षिदाश्रितः ङीषपि षिद्गौरादिभ्यश्च इत्यनेन भवति। सामग्री इति सिद्ध्यति। औचित्यम् औचिति उचितस्य भावः इत्येतस्मिन् विग्रहे तदेव गुणवचनं ब्राह्मणादिभ्यः कर्मणि च इति शयप्रत्ययपक्षे औचित्य इति शब्दः सिद्धः भवति। यस्येति च इत्यादिकं भवन्तः सर्वं जानन्ति एव। पक्षे तु औचिती इति च शब्दः तत्र सिद्धः भवति इति एतावान् विशेषः प्रकृते वर्तते। व्याख्याता किं कथयति इति अपि पश्यामः। मूले अस्माभिः सर्वं दृष्टं वा? चातुर्यं चातुरी, सामग्र्यं सामग्री, औचित्यम् औचिति। सम्यक्। अग्रे अत्र अग्रिमं सूत्रमारभ्यते, परन्तु व्याख्याता किम् उक्तवान् इति पश्यामः। त्वष्यौ तद्धितौ भावे इत्यनुवर्तते। यद्यपि तस्य भावः इति सूत्रे भावशब्दः प्रकृतिजन्यबोधीयप्रकारताश्रयधर्मपरः भावल्युडन्तः इत्यत्र तु भावशब्दः भावबोधक इति भेदः, तथापि भावशब्दः शब्दाधिकारेण अन्यार्थको द्रष्टव्यः। नाम पूर्वं पठितानां भावशब्दस्य पठितस्य भावशब्दस्य भेदः अत्र स्मारितः। ततः प्रकृते भावशब्दः यः सः शब्दाधिकारेण अन्यार्थकः बोध्यः इति अत्र व्याख्यात्रा स्पष्टता क्रियमाणा वर्तते। समीचीनं भवतु। नाम इदानीं वयम् अग्रिमं सूत्रं पठामः। तत्र अग्रिमं सूत्रं भवति कर्मणि च ब्राह्मणादिगुणवचनेभ्यः इति भवति। सम्यक्। तत्र व्याख्याता कथयति चाद्भावे त्वष्यौ इत्याद्यनुवर्तते इति कथयति। एवं खलु। तर्हि सूत्रस्य पदच्छेदमादौ पश्यामः। प्रकृते कर्मणि इति सप्तमी विभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति। ब्राह्मणादिगुणवचनेभ्यः, ब्राह्मणः आदिः येषान्ते ब्राह्मणादयः, गुणस्य वचनं गुणवचनं, ब्राह्मणादयश्च गुणवचनञ्च, ब्राह्मणादिगुणवचनानि तेषां नाम तेभ्यः ब्राह्मणादिगुणवचनेभ्यः इति। ततः प्रकृते नपुंसकं लिङ्गम् इति अधिकारद्वयम् अनुवर्तते। सूत्रस्य अर्थः द्रष्टव्यः। ब्राह्मणादिगणे पठिताः ये सन्ति शब्दाः, अपि च गुणवाचकाः सन्ति ये शब्दाः, तेभ्यः कर्मार्थे विहितः यः प्रत्ययः तदन्तस्य शब्दस्य नपुंसकलिङ्गता ज्ञातव्या। सम्यक्। ब्राह्मणस्य कर्म ब्राह्मण्यम् इति अस्ति। सम्यक्। तर्हि प्रकृते ब्राह्मण इति शब्दात् गुणवचनं ब्राह्मणादिभ्यः कर्मणि च इत्यनेन शयि प्रत्ययः भवति। ब्राह्मण्य इति शब्दः सिद्धः भवति। ततः कर्मणि च ब्राह्मणादिगुणवचनेभ्यः इति प्रकृतसूत्रेण तत्र नपुंसकलिङ्गता भवति इति अत्र विशेषः कश्चन भवति।
ततः वस्तुतः ब्राह्मण्यम् इति नाम वैचित्र्यं किं कर्मणि चेत्युक्तं खलु गतसूत्रे तु तत्र त्वशेयं तद्धितौ इत्युक्तं खलु अपि च भावार्थपरतया तत्र विग्रहः कृतः कर्मणि चापि अत्र इदं विधानम् उच्यमानं वर्तते एवं खलु इति अस्ति। अस्तु ततः अग्रिमं सूत्रं वयं पठामः। तत्र सूत्रम् अग्रे भवति यद्यढग्यगञ्छाश्च भावकर्मणि इति उच्यते। तत्र यद्यढग्यगञ्छाः पुनः वदामि यद्यढग्यगञ्छाः इति प्रथमाविभक्तेः बहुवचनान्तं पदं भवति। भावकर्मणि इति सप्तमीविभक्तेः एकवचनान्तं भवति। नपुंसकं लिङ्गम् इति अधिकारद्वयं च अत्रानुवर्तते। अत्र विग्रहः द्रष्टव्यः। यच्च यत् च यश्च ढक् च यक् च ऐञ्च अणच उञ्च उञ्च छश्च एतेषाम् इतरेतरयोगद्वन्द्वः भवति। सम्यक्। ततः भावकर्मणि भाव च कर्म च एवं खलु भाव कर्म इति समाहारद्वन्द्वः तस्मिन् भावकर्मणि नपुंसकं लिङ्गम् इत्येतद्वयम् अनुवर्तते। मूलसूत्रार्थः उक्तः एतन्तानि क्लीबानि नाम यत् यत् इति प्रत्ययः यस्य अन्ते भवति एवं य ढक् यक् अञ् एवं खलु अण् उञ् अपि च छ एते प्रत्ययाः यस्य अन्ते भवन्ति ते शब्दाः नपुंसकलिङ्गे भवन्ति। पुनश्च भावकर्मणि भावे कर्मणि वा अर्थे एते विहिताः भवेयुः इत्यपि अत्र ज्ञातव्यं खलु इति चिन्तयामि। अग्रे अग्रे पश्यामः उदाहरणेषु। ततः उच्यते स्तेनाद्यन्नलोपश्च स्तेयम् एवं खलु। तत्र स्ते इति शब्दः स्तेन स्तेन चौर्ये इति धातुः भवति। इति धातोः पचाद्यचि स्तेन शब्दः सिद्धः भवति। तर्हि स्तेनस्य भावः कर्म वा इत्येतस्मिन् अर्थे स्तेनाद्यन्नलोपश्च इति सूत्रेण यत् इति प्रत्ययः भवति। सम्यक्। ततः न इत्येतस्य लोपः अपि भवति। अतः स्तेय इत्येव अन्ततः तत्र अवशिष्यते। तत्र प्रकृतसूत्रद्वारा नपुंसकलिङ्गता भवति। अहिंसा सत्या स्तेय ब्रह्मचर्या परिग्रहाः इति योगसूत्रे स्तेय शब्दः आयाति खलु। अथवा अन्यत्रापि वाङ्मये महान् प्रयोगः स्तेयशब्दस्य तत्र तत्र कृतः वर्तते। चौर्यार्थे भवति खलु। अतः इति न, परन्तु तत्र तत्र प्रयोगः दृश्यते इति भावः तावदेव। प्रकृतसूत्रेण नपुंसकलिङ्गता। इदानीम् इदं तु उदाहरणं यत् प्रत्ययान्तस्य यप् प्रत्ययान्तस्य उदाहरणमस्ति सख्यं। तदर्थमग्रे उच्यते सख्युर्यः। व्याख्याता अपि किं कथयन् अस्ति पश्यामः। किं कथयति स्तेनाद्यन्नलोपश्च यद्यपि इदं सूत्रं प्राग् व्याख्यातमेव तथापि इतः प्रभृति कथितनपुंसकत्वस्पष्टप्रतिपत्त्यर्थम् इहोपादानम् इति बोध्यं। सम्यक् सत्यं, परन्तु अत्र नाम प्रत्ययस्मरणाय इदं सूत्रं पठितं वर्तते। वस्तुतः पृथक्तया इदं सूत्रमत्र व्याख्यायते इति तु नास्ति खलु। वा न वा इत्यस्ति विषयः। अस्तु। यत्प्रत्ययस्य उदाहरणमस्ति सख्यं सख्युर्यः इति। तर्हि अत्र तदेव सख्युः बहवः कर्म वा इत्येतस्मिन् अर्थे सख्युर्यः इत्यनेन प्रत्ययः भवति। सखी न षष्ठ्यन्ताद् भवति। सख्युर्यः इत्यनेन प्रत्ययः सति सखी यस्य इत्यनेन इकारलोपे सति सख्या इति शब्दः सिद्धः भवति। ततः अग्रे ढक् प्रत्ययस्य क्रमः भवति। तदर्थं मूले उक्तं कविज्ञात्योर्ढक् कापेयम् इत्यस्ति। सम्यक्। कपेः भावः कर्म वा इत्यर्थे षष्ठ्यन्तात्
कपिज्ञात्योर्ढक् इत्यनेन ढक् इति प्रत्ययः भवति। अतः कपि ढ तस्य ढकारस्य ए आदेशः कपि ए आदिवृद्ध्यादिकं कृत्वा यस्य इति इत्यादिकं कृत्वा कापेय इति भवति। प्रकृतसूत्रेण यद्य ढग् इत्यादिसूत्रद्वारा पुल्लिङ्गता नपुंसकलिङ्गता भवति कापेयम् इति सिद्धं भवति। समीचीनम्। अग्रे तत्र कथयति मूले पत्यन्तपुरोहितादिभ्यो यक् आधिपत्यं यगन्तस्य उदाहरणं। सम्यक्। तर्हि अधिपतेः भावः कर्म वा इति विग्रहे सति तत्र अधिपति इति शब्दात् पत्यन्तपुरोहितादिभ्यो यक् इत्यनेन यक् इति प्रत्ययः भवति। अधिपति यक् कित्वात् आदिवृद्धिः भवति। आधिपति य पुनः यस्य इति इत्यनेन इकारस्य लोपः भवति। आधिपत्य आधिपत्य इति सिद्धं भवति। यद्य ढगे इत्यादि सूत्रद्वारा नपुंसकलिङ्गता भवति आधिपत्यम् इति सिद्ध्यति। सम्यक्। ततः यक् यक् प्रत्ययान्तस्य खलु इति आधिपत्यम् इति सिद्धम्। अग्रे ऐ इति प्रत्ययः भवति। ऐ प्रत्ययान्तस्य उदाहरणम् अधुना द्रष्टव्यं वर्तते। तत्र प्राणभृज्जाति वयोवचनोद्गात्रादिभ्यो इति खलु उच्यमानं वर्तते मूले। नाम एतेन सूत्रेण औष्ट्रम् इत्यत्र ऐ प्रत्ययेन औष्ट्र इति शब्दः सिद्धः भवति इति भावः। औष्ट्रस्य भावः कर्म वा इति विग्रहे सति प्राणभृज्जाति इत्यादि सूत्रद्वारा ऐ प्रत्ययः भवति। आदिवृद्ध्यादिकं कृत्वा औष्ट्रशब्दः सिद्धः भवति। प्रकृते नपुंसकलिङ्गता सूत्र यद्य ढग् इत्यादि सूत्रद्वारा नपुंसकलिङ्गे सति औष्ट्रशब्दः सिद्धः भवति। ततः अग्रे अग्रिमः प्रत्ययः अण् इति उक्तः। तत्सम्बद्धम् उदाहरणम् अत्र उच्यते। नाम मूले उच्यते हायनान्तयुवादिभ्यो द्वैहायनम् इति खलु उच्यते। तर्हि तत्र द्विहायनस्य भावः कर्म वा इति विग्रहे द्विहायन इति षष्ठ्यन्तात् हायनान्तयुवादिभ्यो इत्यनेन अणप्रत्ययः भवति। द्वैहायन यस्य इति अकारलोपे सति द्वैहायन इति शब्दः सिद्धः भवति। तस्य यद्यढग् इत्यादि प्रकृतसूत्रद्वारा नपुंसकलिङ्गता भवति द्वैहायनम् इति सिद्धं भवति। ततः तत्र अग्रे प्रत्ययः भवति। सूत्रे यः पठितः भवति मुञ् इति एवं खलु। तदनन्तरं छ प्रत्ययः मुञ् इत्येतस्य उदाहरणस्य विषये मूले कथयति द्वन्द्वमनोज्ञादिभ्यो मुञ् पितापुत्रकम् इति साध्यते। एवं खलु। पिता च पुत्रश्च इति इतरेतरयोगद्वन्द्वः क्रियते। तदा पितापुत्रौ इति जायते। पितापुत्रयोः भावः कर्म वा इति विग्रहे तत्र द्वन्द्वमनोज्ञादिभ्यश्चितेन ऊञ् प्रत्ययः भवति। पितापुत्र अक एवं खलु। पितापुत्रक इति सिद्ध्यति प्रकृतसूत्रेण। तत्र तन्नाम नपुंसकलिङ्गता भवति इति भावः। सम्यक्। तदनन्तरं होत्राभ्यश्चः अच्छावाकीयम् इति अग्रे उच्यते। तत्र अच्छावाकस्य भावः कर्म वा। अच्छावाक् इति ऋत्विग्विशेषः कश्चन भवति। भावः कर्म वा इति विग्रहे होत्राभ्यश्चः इति सूत्रेण छ प्रत्ययः सति तस्य इ आदेशे सति अच्छावाकीय इति शब्दः सिद्धः भवति। तस्य नपुंसकलिङ्गता भवति। अच्छावाकीयम् इति रूपं सिद्धं भवति। ततः कथयति अव्ययी भावः अधिस्त्री। अत्र नपुंसकलिङ्गविधानस्य स्मारणं कारितमस्ति। पठितेन सूत्रणस्य सम्बन्धः नास्ति। अव्ययीभावः इत्यनेन तत्र स्त्रियाम् इत्येतस्मिन् अर्थे यतः हरौ इत्येतस्मिन् अर्थे अधिहरि इति रूपं साध्यते। तद्वत् प्रकृते स्त्रियाम् इति अर्थे अधिस्त्री इति साध्यते। अस्य सर्वापि प्रक्रिया अस्माभिः समासप्रकरणे अवलोकितैव। अतः प्रकृते नपुंसकलिङ्गता भवति। सम्यक्। अतः सूत्रेण नाम गतसूत्रेण पठितेन अस्य सम्बन्धः नास्ति। नपुंसकलिङ्गविधानमत्र मध्ये स्मारितं वर्तते तावदेव। सम्यक् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रमादाय वयम् अग्रिमे पाठे उपस्थिताः भविष्यामः। अद्यतनपाठः तावदत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते।
श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तौष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम्। एवञ्च अस्य नपुंसकाधिकारप्रकरणस्यास्य अस्माकं प्रथमः एषः पाठः सम्पन्नः अभूत्। एवञ्च आहत्य अद्य लिङ्गानुशासनम् इत्याख्यस्य प्रकरणस्य सप्तमः पाठः सम्पन्नतां गतः। मध्ये अत्र पुल्लिङ्गाधिकारस्य पञ्चमः च पाठः सम्पन्नतां गतः। नपुंसकलिङ्गाधिकारस्य च प्रथम एष पाठः अपि सम्पन्नतां गतः। अग्रिमं सूत्रमादाय वयम् अग्रिमे पाठे उपस्थिताः भविष्यामः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।